पृष्ठ संख्या तीस षठ पाठ सदाचार इस पाठ में सदाचार यानी अच्छे आचरण और व्यवहार के लिए नीति के छह श्लोक दिए गए हैं श्लोक संख्या एक यस्मिन देशे यह आचार पर्यक्रमागतः वर्णानां सान्तरालानाम् स सदाचार उच्यते श्लोक संख्या दो श्वः कार्यमद्य कुर्वेत पूर्वाह्णे चापराणिकम् नी प्रतीक्षते मृत्यु कृतमस्य नवाकृतम् श्लोक संख्या तीन सत्य ब्रूयात् प्रिय ब्रूयात न ब्रूयात्सत्यम्रिय ब्रूयात धर्म सनातनः श्लोकसंख्या चार सर्वदा व्यवहारे स्यात् सत्यता तथा ऋजुता मृदुता चापि कौटिल्यं न कदाचन संख्या पाच श्रेष्ठं जनं गुरुं चापि मातरं पितरं तथा मनसा कर्मणा वाचा सेवेत सततं सदा संख्या छे मित्रेण कलहं कृत्वा न कदापि सुखी जनः इति ज्ञात्वा प्रयासेन तदेव परिवर्जयेत्